ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं चत्वारिंशत्तमं दशकं पूतनामोक्षम्। तदनु नन्दममन्दशुभास्पदं नृपपुरीङ्करदानकृते गतं समवलोक्य जगादभवत्पिता विदितकंससहायजनोद्यमः। अयि सखे तव बालकजन्म मां सुखयतेऽद्य निजात्मज जन्मवत् इति भवत्पितृताव्रजनायके समधिरोऽप्यशशंस तमादरात्। इह च सन्त्यनिमित्तशतानि ते कटकसीम्नि ततो लघुगम्यताम् इति च तद्वचसा व्रजनायकः भवदपायभियादृतमाययौ। अवसरे खलु तत्र च काचन व्रजपदे मधुराकृतिरङ्गना तरलषट्पदलालितकुन्तला कपटपोतकते निकटङ्गता। सपदि साहृतबालकचेतना निशिचरान्वयजा किल पूतना व्रजवधूष्विह केयमिति क्षणं विमृशतीषु भवन्तमुपाददे। ललितभावविलासहृतात्मभिः युवतिभिः प्रतिरोद्धुमपारिता स्तनमसौ भवनान्तनिषेदुषी प्रददुषी भवते कपटात्मने। समधिरुह्य तदङ्कमशङ्कितः त्वमथ बालकलोपनरोषितः महदिवाम्रफलङ्कुचमण्डलं प्रतिचुचूषिथ दुर्विषदूषितम्। असुभिरेव समन्धयति त्वयि स्तनमसौ स्तनितोपमनिस्त्वना निरपतद्भयदायिनि जौवपुः प्रतिगता प्रविसार्य भुजावुभौ। भयदघोषणभीषणविग्रहश्रवणदर्शनमोहितवल्लवे व्रजपदे तदुरस्थलखेलनं ननु भवन्तमगृह्णत गोपिकाः। भुवनमङ्गलनामभिरेव ते युवतिभिर्बहुधा कृतरक्षणः त्वमयि वातनिकेतननाथ माम् अगदयन् कुरुतावकसेवकम्। इति श्रीमन्नारायणीये पूतनामोक्षन् नाम चत्वारिंशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।